नमस्काराः। वयम् अत्र दशमीकक्ष्यायाः कृते ठक् इति व्याकरणविषयं पश्यामः। अधोलिखितानि वाक्यानि पठामः। Let us read the sentences given. एषः प्राथमिकः विद्यालयः अस्ति। एषा साप्ताहिकी पत्रिका अस्ति। एतत् ऐतिहासिकं स्थलम् अस्ति। एषः वैदिकः पण्डितः अस्ति। एषः पौराणिकः ग्रन्थः अस्ति। Now let us select the adjectives and nouns from these sentences. एतेषु वाक्येषु विशेषणपदानि कानि सन्ति, विशेष्यपदानि च कानि सन्ति इति पश्यामः। विशेषणम् adjective, विशेष्यं noun. प्राथमिकः विशेषणपदम्, विद्यालयः विशेष्यपदम्। साप्ताहिकी adjective, पत्रिका noun. ऐतिहासिकम् adjective, स्थलं noun. वैदिकः विशेषणपदम्, पण्डितः विशेष्यपदम्। पौराणिकः विशेषणपदम्, ग्रन्थः विशेष्यपदम्। इदानीम् एतेषु विशेषणपदेषु मूलशब्दः कः भवति? एतेषु विशेषणपदेषु प्रत्ययः च कः अस्ति इति पश्यामः। Now we will disjoin these adjectives into prakriti and pratyaya. प्राथमिकः प्रथम प्लस ठक्। साप्ताहिकी सप्ताह प्लस ठक् प्रत्ययः। ऐतिहासिकम् इतिहास प्लस ठक् प्रत्ययः। वैदिकः वेद प्लस ठक् प्रत्ययः। पौराणिकः पुराण प्लस ठक् प्रत्ययः। अस्माभिः दृष्टं यत् प्राथमिकः इत्यत्र मूलशब्दः प्रथम तदनन्तरं ठक् प्रत्ययः। साप्ताहिकी सप्ताह इति मूलशब्दः तदनन्तरं ठक् इति प्रत्ययः। ऐतिहासिकम् इतिहास इति मूलशब्दः ठक् च प्रत्ययः। वैदिकः वेद इति मूलशब्दः ठक् इति च प्रत्ययः। पौराणिकः पुराण इति मूलशब्दः ठक् च प्रत्ययः भवति। एतेषु मूलशब्देषु प्रथमः स्वरः स्वरवर्णः कः भवति इति पश्यामः। Now let us find out what is the first vowel in these मूल शब्दास. प्रथम वर्ण विन्यासं कुर्मः चेत् इप्
plus ir plus ha plus it plus a plus im plus a. अत्र प्रथमस्वरः अस्ति a. Second word, let us take saptah. What is the first vowel here? That is a. Let us take the third word, itihasa. Let us disjoin the word. The first vowel is e. Now let us take the fourth word, veda, and let us disjoin the word. Uv plus a plus id plus a. The first vowel is ye. Now the last word, purana. Let us disjoin p plus u plus ir plus a plus in plus a. What is the first vowel? U. एतेषां प्रथमस्वराणां वृद्धिः भवति. अर्थात मूलशब्दे यः प्रथमस्वरः अस्ति तस्य वृद्धिः भवति. मतलब मूल शब्द में जो पहला स्वर वर्ण है उसकी वृद्धि हो जाती है. ठक च इक भवति. जो प्रत्यय हम जोड़ते हैं ठक, वो इक बन जाता है. यथा, फॉर एग्जाम्पल, a, the letter, the vowel a will become a while joining. For example, samaja for tak. Samaja plus tak will become samajika. Yi एवं ये किं भवति? ऐ भवति. उदाहरणार्थम् इतिहास प्लस ठक्. प्रथमः स्वरः कः भवति? इ. यदि वयं योजयामः इ किं भवति? ऐ भवति. ठक् किं भवति? इक भवति. अतः ऐतिहासिक. द्वितीयम् उदाहरणं पश्यामः. देव प्लस ठक्. Here what is the first vowel? Ye. While joining ye will become what? I. Tak pratyaya will become what? Ika. Daivika. Now we'll move on to next example. Wu and wu or wo will become au. Udaharanartham udyoga plus tak. मूल शब्दः कः भवति? उद्योग. मूल शब्दे कः प्रथम स्वरवर्णः अस्ति? उ. अनन्तरं कः प्रत्ययः भवति? ठक्. यदा वयं योजयामः प्रथम स्वरः उ कथं भवति? औ. ठक् प्रत्ययः च किं भवति? इक. अतः औद्योगिक. वयम् इदानीं किञ्चित् विस्तृतरूपेण पश्यामः. Now let us see in detail. Sharira plus ठक्. अत्र ठक् प्रत्ययः. योजनेन किं भवति? ठक् इक भवति. रूपं भवति शारीरिक. अस्य पुल्लिङ्गे शारीरिकः इति रूपं भवति. अस्य रूपं रामशब्दवत् भवति. बालकशब्दरूपवत् भवति. स्त्रीलिङ्गे शारीरिकी नदी शब्दरूपवत् भवति.
नपुंसकलिंगे च शारीरिकं फलं शब्दरूपवत् भवति। उदाहरणार्थं कानिचन पदानि पश्यामः। वेद प्लस टक वैदिक पुल्लिंगे वैदिकः वैदिकौ वैदिकाः स्त्रीलिंगे वैदिकी वैदिक्यौ वैदिक्यः नपुंसकलिंगे वैदिकं वैदिके वैदिकानि। परीक्षा विषये अयं प्रश्नः कथं पृच्छ्यते इति पश्यामः। इदं धार्मिकं नगरम् अस्ति। In the sentence, what is the word underlined? Dharmikam. We are going to split the word into Prakriti and Pratyaya. The options are there: Dharma plus Tak, Dharma plus Tak, Dharma plus Tavatu. The correct option is Dharma plus Tak. द्वितीयम् उदाहरणं पश्यामः। अयं विज्ञान प्लस टक पुरुषः अस्ति। विज्ञान प्लस टक वैज्ञानिक। पुनः पुरुषः इति पुल्लिंगे प्रथमा विभक्तौ एकवचने च भवति। अतः विज्ञान प्लस टक वैज्ञानिकः इति रूपं भवति। We'll see in the option वैज्ञानिकी वैज्ञानिकं वैज्ञानिकः. Yes, that is the correct answer. भारतस्य भौगोलिकी स्थितिः उत्तमा अस्ति। भौगोलिकी विशेषणपदं, स्थितिः विशेष्यपदं। स्थितिः स्त्रीलिंगे प्रथमा विभक्तौ एकवचने अस्ति। अतः भौगोलिकी स्त्रीलिंगे प्रथमा विभक्तौ एकवचने च। विभाजनं कुर्मः। भूगोल प्लस ठक भौगोल प्लस ठक भूगोल प्लस ठक उत्तमम् उत्तरम् अस्ति। भूगोल प्लस ठक। इयं कल्पना प्लस ठक कथा अस्ति। वाक्ये अस्मिन् विशेष्यपदं किम् अस्ति? कथा। विशेषणपदं किं भवितुमर्हति? कल्पना प्लस ठक। कथा इति विशेष्यपदस्य लिंगं स्त्रीलिंगं, विभक्तिः प्रथमा विभक्तिः, वचनम् एकवचनम्। अतः कल्पना प्लस ठक स्त्रीलिंगे प्रथमा विभक्तौ एकवचने च स्यात्। किं भवितुमर्हति? काल्पनिकः, काल्पनिकाः, काल्पनिकी। भवन्तः शुद्धम् उत्तरं वदन्ति काल्पनिकी। अत्र अभ्यासार्थं कानिचन ठक् प्रत्यय युक्त विशेषणपदानि पश्यामः। प्रकृतिकी एवं प्रत्ययः, पुल्लिंगे स्त्रीलिंगे नपुंसकलिंगे च रूपं कथं भवति इति पश्यामः। नगर प्लस ठक्
नागरिकः नागरिकी नागरिकम् अध्यात्म प्लस ठक आध्यात्मिकः आध्यात्मिकी आध्यात्मिकम् मंगल प्लस ठक मांगलिकः मांगलिकी मांगलिकम् अर्थ प्लस ठक आर्थिकः आर्थिकी आर्थिकम् बुद्धि प्लस ठक बौद्धिकः बौद्धिकी बौद्धिकम् प्रकृति प्लस ठक प्राकृतिकः प्राकृतिकी प्राकृतिकम् उपचार प्लस ठक औपचारिकः औपचारिकी औपचारिकम् प्रयोग प्लस ठक प्रायोगिकः प्रायोगिकी प्रायोगिकम् धन्यवादाः। अयं वेङ्कटेशः पुनः एकवारं सर्वेषां कृते धन्यवादान् व्याहृत्य विरमति। धन्यवादाः।